कलत्रं भजे पञ्चवक्त्रम् सोमनाथं च श्रीशैले मल्लिकार्जुनम् उज्जयिनं महाकालम् ओङ्कारममलेश्वरं केदारं हिमवत्पृष्ठे डाकिन्यां भीमशङ्करं वाराणस्यां च विश्वेशं त्र्यम्बकं गौतमीतटे वैद्यनाथं चिताभूमो नागेशं दारुकावने सेतुवन्दे च रामेशं पुष्पेशं च शिवालये विशतानि नामानि प्रातरुत्थाय या पठे सर्वपापविनिर्मुक्ता सर्वसिद्धिफलो भवेत्। पुलकभूषणमाश्रयन्ते भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृता किल विभूतिरपाङ्गलिः माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा महोद्विदधति वदने मुरारे प्रेमत्रपाप्रणयितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाया विश्वामरेन्द्रपदविभ्रमदानदक्षम् हेतुरधिकं मुरभिद्यसु ईशन्निषीदतु महि क्षणार्धम् इन्दीवरोदरसहोदर इन्दिरायाः अमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मनेत्रं बुद्ध्यै भवेन्मम भुजङ्गशयाङ्गनाय भावन्तरे मधुजितः श्रुतकौस्तुभेया हारावली वहरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणवा वहतु मे कमलालयाया कालाम्बुदालिललितो रसिकैटभारेर्धाराधरे स्फुरति याटनिरङ्गनेव मातु समस्तजगतां महनीयमूर्तेर्भद्राणि मे दिशतु भार्गवनन्दनाय प्राप्तं पदं प्रथमतः किल यत्र भावान् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापते तदिहमन्तरङ्गशिशो विशर्णे दुष्कर्मघर्ममपनीय चिराय दूरं नारायणप्रणयनी नयनाम्बुवाः इष्टाविशिष्टमतयोऽपि ययादयार्द्र दृष्टा त्रिविष्टपपदं सुलभं लभन्ते दृष्टे प्रविष्टकमलोदरदीप्तिरिष्टं पुष्टिं कृशिष्ट मम पुष्करविष्टराय तेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नभस्त्रिभुवनैकगुणस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूते नमोऽस्तु सोमामृतसोदराय नमोऽस्तु नारायणवल्लभाय सम्पत्कराणि सकलनन्दनानि साम्राज्यदानि विभवानि सरोरुहाक्षि तद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्यै